नमो नमः। तंत्रयुक्ति प्राचीना भारतीय शोधाभिव्यक्ति पद्धति। गते प्रवचने तावत् द्वितीय प्रविभागे तंत्रयुक्तीनां परिचयः इत्यस्मिन् वयं विचारविनिमयं चर्चां कुर्वन्तः आस्म। तत्र तावत् तंत्रयुक्तीनां परिभाषा व्युत्पत्तिः परिचयः इत्ययम् अंशः दृष्टः। तंत्रयुक्ति प्रयोगस्य इतिहासः संस्कृतसाहित्ये प्रायः 700 संख्याकानि वर्षाणि आसन्। तमिळ्भाषासाहित्ये तावत् 102 संख्याकानि वर्षाणि आसन् इत्यपि वयं दृष्टवन्तः। अस्मिन् प्रवचने व्याख्याने तंत्रयुक्तीनाम् अवयवाः के, अनन्तरं शास्त्रेषु च विवेचितानि तंत्रयुक्तीनां प्रयोजनानि कार्याणि कानि इति एनम् अंशं वयं चिन्तयामः। तंत्रयुक्तीनाम् अवयवाः के? विशिष्य तंत्रयुक्तिषु त्रीणि मूलतत्वानि अथवा त्रयः मुख्याः अंशाः भवन्ति। एकः तंत्रयुक्तयः इत्येव। लेखनार्थप्रतिपादनाय सुव्यवस्थितग्रन्थरचनासाधनानि तानि। तासां सामान्यतः संख्या 32, किन्तु ग्रन्थानुसारं संख्या प्रभेदः भवति किञ्चिदिव। द्वितीयः अंशः भवति तंत्रयुक्तिषु तंत्रगुणाः इति। 19 संख्याकाः तंत्रगुणाः। उत्तमग्रन्थलक्षणानि तानि। अनन्तरञ्च तंत्रदोषाः, सुव्यवस्थितग्रन्थबाधकदोषाः 15 संख्याकाः भवन्ति। 32 तंत्रयुक्तयः विशिष्य अर्थशास्त्रे भवन्ति। अर्थशास्त्रस्य 15 अधिकरणे, अन्तिमे अधिकरणे तेषाम् उल्लेखः भवति। अधिकरणं, विधानं, योगः, पदार्थः, हेत्वर्थः इत्येवं अतिक्रान्तावेक्षणम्, अनागतावेक्षणं, विकल्पः, समुच्चयः, ऊह्यम् इत्येवमादि 32 तंत्रयुक्तयः अर्थशास्त्रे परिगणिताः भवन्ति। चरकसंहितायां 36 तंत्रयुक्तयः, सुश्रुतसंहितायां पुनः 32 तंत्रयुक्तयः इत्येवं ग्रन्थानुसारं तंत्रयुक्तीनां संख्या भेदः भवति। तंत्रगुणाः तावत् 19 संख्याकाः चरकसंहिताव्याख्याने पठिताः। तत्र सुमहद्यशस्वी, धीरपुरुषसेवितम्, आप्तजनपूजितम्, अर्थबहुलं, त्रिविधशिष्यबुद्धिहितम्, अपगतपुनरुक्तम् इत्येवम् आदि आशुप्रबोधकं, लक्षणवत्, उदाहरणवत् इत्येवमन्तम् एवं 19 तंत्रगुणाः भवन्ति। तंत्रदोषाः तावत् 15 संख्याकाः अष्टांगहृदयस्य सर्वांगसुन्दरव्याख्यायां दृश्यन्ते। अप्रसिद्धशब्दं, दुष्प्रणीतम्, असंगतार्थम्, असुखारोहि पदं, विरुद्धम् इत्येवं, व्याहतम्, अनर्थकं, भिन्नक्रमम् इत्येवमन्तं तत्र तंत्रदोषाः परिगणिताः। इत्येवं एते त्रयः अंशाः तंत्रयुक्त्यध्ययन उद्युक्तैः जनैः अवश्यमेव ज्ञेयाः। तेषां विशिष्य तंत्रयुक्तीनां तत्र एतेषु त्रिषु तंत्रयुक्तीनां लक्षणानि उदाहरणानि च सविस्तरम् अग्रे दृश्यन्ते। तंत्रगुणानां तंत्रदोषाणां च सामान्यतः अर्थविवेचनं क्रियते।
इति अयम् अग्रिमः विषयः। परिचयः इति कारणेन इदानीं वयं तन्त्रयुक्तीनां परिचयं प्राप्नुवन्तः स्मः इति कारणेन अधिकं विवेचनम् अधुना न क्रियते। अग्रिमेषु प्रवचनेषु तन्त्रयुक्तीनां विस्तरशः तत्र उदाहरणानि प्रदर्श्यन्ते, चर्चा च क्रियते। तन्त्रयुक्तिपरिचयस्य अन्तिमः विषयः भवति शास्त्रेषु विवेचितानि तन्त्रयुक्तीनां प्रयोजनानि इति। सामान्यतः इदं किमर्थं क्रियते, अयम् अंशः किमर्थम् उच्यते इति चेत्, भगवद्गीता उदाहरणार्थं भगवद्गीतायां नानातत्त्वानि बोध्यन्ते। अर्जुनस्य यदज्ञानं तन्निवारयितुम् अर्जुनं निमित्तीकृत्य अस्माकं सर्वेषाम् अविद्याप्रभावं विनिवार्य ज्ञानमार्गे प्रवर्तनार्थं तत्र भगवद्गीता कथिता। किन्तु अध्यात्मशास्त्रं भगवद्गीता, किन्तु अधुना प्रबन्धनशास्त्रेपि भगवद्गीतायाः विचाराः अर्थात् सिद्धाः उपयुज्यन्ते, अर्थापत्या उपयुज्यन्ते। एवं तन्त्रयुक्तयः अपि अन्यदर्थं प्रवृत्ताः तत्र शोध अभिव्यक्त्यर्थम् अपि उपयुज्यन्ते इति वा, अथवा साक्षात् तेषां प्रयोजनं शोध ग्रन्थ अभिव्यक्त्यर्थमेव इत्यस्ति वा इति। अर्थात् सिद्धं प्रयोजनं वा तन्त्रयुक्तीनां रिसर्च् मेथडालजी इति परिगणनम्, अथवा साक्षात् तद् रिसर्च् मेथडालजी एव वा इति अस्माभिः अवगन्तव्यम्। अर्थात् सिद्धिर्नास्ति, साक्षादेव तन्त्रयुक्तीनां निर्माणं तत्र व्यवस्थितशोधप्रबन्धनिर्माणार्थम् इत्येव अस्ति इति अस्माभिः अवगन्तव्यम्। तदर्थं कानिचन प्रमाणानि प्रस्तूयन्ते। विशिष्य तत्र चरकसंहितायां कश्चन श्लोकः तन्त्रयुक्तीनां विषये पठ्यते। अन्ते तन्त्रयुक्तिसन्दर्भे तस्य विवरणादिकं कृत्वा तन्त्रयुक्तीनां प्रयोजनं पठ्यते। यथाम्बुजवनस्यार्कः प्रदीपो वेश्मनो यथा प्रबोधप्रकाशार्थाः तथा तन्त्रस्य युक्तयः इति। अम्बुजवनस्य अर्कः, अम्बुजानां वनं नाम पद्मानां समूहः अस्ति। तस्य अर्कः यथा तथा तन्त्रस्य युक्तयः। अर्को नाम सूर्यः। यदा सूर्यः उदेति तदा अम्बुजवनस्य किं भवति, प्रबोधः भवति। एवं प्रबोधार्थं तन्त्रयुक्तयः इति एकम् उज्ज्वलम् उदाहरणं। किञ्च प्रदीपो वेश्मनो यथा इति, तथा तन्त्रस्य युक्तयः इति। तन्नाम अन्धकारावृते गृहे प्रदीपः योज्यते, दीपः ज्वाल्यते चेत् तत्र प्रकाशः जायते। अदृश्यमानानि वस्तूनि दृष्टिपथम् आयान्ति प्रकाशप्रसारेण। एवमेव यथा अम्बुजवनस्य अर्कः, तथा तन्त्रस्य कृते, शास्त्रस्य कृते इमाः युक्तयः। यथा प्रबोधकर्यः युक्तयः, यथा वेश्मनः गृहस्य प्रदीपः, तथा तन्त्रस्य शास्त्रस्य कृते इमाः युक्तयः प्रकाशप्रदाः इति। अद्भुत प्रबोध प्रकाशार्थता तन्त्रयुक्तीनां तत्र साधिता अस्ति। एतद्विषये एव चक्रपाणिदत्तः व्याख्याता आयुर्वेददीपिकाकारः चरकसंहितायाः, सः कथयति यथा अम्बुजवनस्य संकुचितस्य विस्तारकः अर्कः तथा
संकुचितस्य अर्थस्य विस्तारकाः तन्त्रयुक्तयः प्रबोधनाद् भवन्ति इति वदति। अंबुजवनं संकुचितं भवति, सूर्योदयेन विस्तारितं भवति। एवमेव शास्त्रगतानां विचाराणां विस्पष्टतार्थं तत्र विशदीकरणार्थं तन्त्रयुक्तयः अपेक्षिताः। तदेव प्रबोधशब्दस्य तात्पर्यम् इति व्याख्याति। दीपदृष्टान्तेन तु यथा दीपः तमसा पिहितं प्रकाशयति तथा हेत्वादिकाः तन्त्रयुक्तयः सन्तमर्थं गूढं प्रकाशयन्ति इति दर्शयति। तन्नाम यथा तत्रैव व्याख्यानेन इदं स्पष्टं, विद्यमानानां किन्तु अदृष्टिगोचराणां तत्त्वानां प्रकाशार्थमपि तन्त्रयुक्तयः सहकुर्वन्ति इति। एवं प्रबोधप्रकाशार्थाः तन्त्रयुक्तयः। तर्हि शास्त्रस्य विचारविस्तारार्थं शास्त्रगतनिगूढार्थप्रकाशार्थं च तन्त्रयुक्तीनां स्थानम् अस्ति। अतः स्वयं शोधपद्धतित्वेनैव शास्त्रेष्वपि परिगृहीतं प्रबोधार्थं प्रकाशार्थम् इति अस्माभिः चरकसंहितावाक्येन ज्ञातुं शक्यते। एवमेव सुश्रुतसंहितायामपि यत्र तन्त्रयुक्तीनां 32 संख्याकानाम् उपयोगः कृतः, प्रयोगः कृतः, तत्रापि वाक्ययोजनम्, अर्थयोजनम्, असद्वादिप्रतिषेधः, स्ववाक्यसिद्धिः, अव्यक्त लीन अनिर्मल प्रसाधनम् इत्येवं तन्त्रयुक्तीनां प्रयोजनानि कथितानि सन्ति। वाक्ययोजनं नाम अन्वयः, अन्वयसाधनं। तत्र वाक्यानि कदाचित् ग्रन्थकर्त्रा रचितानि इतस्ततः गतानि स्युः, तेषां संयोजनं कृत्वा तस्य वाक्यस्य अर्थस्य स्पष्टीकरणम् एकं प्रयोजनम्। अर्थयोजनं कदाचित् वाक्यानि सम्यक् लिखितानि भवन्ति, तदन्तर्गतानाम् अर्थानां संगतिसम्पादनं तदपि तन्त्रयुक्तेः कार्यं, तस्य उपयोगस्य प्रयोजनम् इत्यपि आचार्येण सुश्रुतेन कथितमस्ति। किञ्च असद्वादिप्रतिषेधः, ये स्वसिद्धान्तविरुद्धाः अथवा दोषदूषितं विचारं कथयन्ति, तेषां निषेधः करणीयः। यत्किञ्चित् शोधकार्यम् इति यदि उच्यते तर्हि तत् कार्यं केवलं किञ्चित् मनसि स्फुरितं विचारं प्रकटयेत् इति नास्ति। तत् कार्यं पूर्वतनविचाराणां परामर्शं कृत्वा तस्य युक्तायुक्तता परीक्षणपुरस्सरं युक्तस्य प्रतिष्ठापनम् अयुक्तस्य प्रतिषेधं च कुर्यात्। तदा एव तत् कार्यं शुद्धं शोधकार्यं भवितुमर्हति। अतः असद्वादिप्रतिषेधः शोधग्रन्थे अत्यन्तं मुख्यं स्थानम् आवहति। तस्मात् असद्वादिप्रतिषेधार्थं तन्त्रयुक्तयः सहकुर्वन्ति, पूर्वपक्षः इत्यादि तन्त्रयुक्तयः। स्ववाक्यसिद्धिः, स्वस्य स्वेन अवगतस्य स्वस्य शोधकार्येण तत्र तस्य निष्कर्षरूपेण गृहीतस्य तात्पर्यस्य च प्रतिष्ठापनं करणीयं। तदर्थमपि उपायसूचकं तन्त्रयुक्तिषु विद्यमानं युक्तिजातम् इति वयं द्रष्टुं शक्नुमः। सः अपि अंशः तत्र तन्त्रयुक्तीनां प्रयोजनत्वेन सुश्रुतेन आचार्येण कथितमस्ति। किञ्च अव्यक्तानां नाम अस्पष्टानां, लीनानां निगूढानां, अनिर्मलानां नाम दोषदूषितानां विचाराणां स्पष्टीकरणम्, अव्यक्तानां विषयाणां व्यक्तीकरणं, लीनानाम् अर्थानाम् उद्धरणं
अनिर्मलानाम् अर्थानां तत्र निर्मलीकरणं कृत्वा तस्य प्रतिष्ठापनम् इत्येवं प्रयोजनानि तन्त्रयुक्तीनां सुश्रुताचार्येण कथितानि अस्माभिः द्रष्टुं शक्यन्ते। किञ्च अन्येपि ये अर्वाचीनाः विद्वांसः तेपि तन्त्रयुक्तीनां विषये चिन्तनं कृतवन्तः सन्ति। NE मुथुस्वामी महोदयः यः तन्त्रयुक्तिविचारः नीलमेघभिषजा विरचितः अयं तन्त्रयुक्तिविचारः इत्ययं ग्रन्थः अस्ति, तस्य सम्पादकाः तेषां वचने तेषां तत्र प्रास्ताविकवचनेषु एवं ते कथयन्ति। तन्त्रयुक्तिः वैज्ञानिकग्रन्थरचनायां विविधविषयाणां समग्रप्रस्तुतिं सुनिश्चितं करोति इति। अयम् अत्यन्तम् एकः विशिष्टः अंशः, समग्रप्रस्तुतिः। लेशतः कथनं न भवति। लेशतः कथितं चेत् तस्य परिपूर्णता न भवति, शास्त्रस्यापि सिद्धिः न भवति। समग्रतया प्रस्तुतिः क्रियते चेदेव शास्त्रेण यत्किञ्चित् कार्यं सम्यक् प्रतिपादितम् इति ग्रहीतुं शक्यते। तस्मात् इमाः 32 तन्त्रयुक्तयः सर्वाङ्गीणप्रस्तुत्यर्थं सहकुर्वन्ति इति मुथुस्वामी महोदयस्य विचारः। सा वैज्ञानिकग्रन्थानां शब्दविन्यासं शैलीं च परिष्करोति इति। तर्हि भाषादृष्ट्यापि तन्त्रयुक्तीनां फङ्क्षन् प्रयोजनम् अस्माभिः द्रष्टुं शक्यते। एस्थर् सालमन् इति महाभागा स्वस्य पुस्तके इंडियन डायलेक्टिक्स इत्यस्मिन् पुस्तके सा तन्त्रयुक्तीनां प्रयोजनं कथयति। विचाराणां व्याख्यानम् इति। सो ये अर्थाः अत्यन्तं संक्षेपेण कथिताः तेषां विस्तारः तन्त्रयुक्त्या क्रियते। ग्रन्थे शब्दानां विन्यासस्य तेषां परस्परसम्बन्धानां च विवेचनस्य च कार्यं निर्वहन्ति तन्त्रयुक्तयः इत्यपि अस्माभिः द्रष्टुं शक्यते। एस्थर् सालमन् इत्यनया कथितम् इत्थं। शैलीविशेषाणां निरूपणं च तन्त्रयुक्तेः कार्यम् इत्यपि सा कथयति। इत्थञ्च वयं पश्यामः तत्र प्रबोधः, प्रकाशः, अव्यक्तलीन अनिर्मलप्रसाधनं, असद्वादिप्रतिषेधः, स्ववाक्यसिद्धिः इत्येवं सुश्रुतेनापि चरकेणापि आचार्येण एतत् सर्वं कथितं। वाक्ययोजनम्, अर्थयोजनम् इत्यादि अपि प्रयोजनं कथितम् इति। एतानि सामान्यतः तन्त्रयुक्तितः किं निरीक्षितुं शक्यते इति एतत् सर्वम् अस्माभिः अवगन्तुं शक्यते। किञ्च इदमपि प्रयोजनं चरकसंहितायां यत् कथितं तदवधेयम्। अधीयानोऽपि शास्त्राणि तन्त्रयुक्त्या विनाभिषक् नाधिगच्छति शास्त्रार्थान् अर्थान् भाग्यक्षये यथा इति कश्चन श्लोकः अपि चरकाचार्येण रचितः तन्त्रयुक्तेः मुख्यत्वं प्रतिपादयितुं। जनाः शास्त्राणि पठन्ति, पुस्तकानि पठन्ति, प्रारम्भिकमुखपुटादारभ्य अन्तिमपुटपर्यन्तं पठन्ति, अन्तिमपङ्क्तिपर्यन्तमपि पठन्ति। तस्य शास्त्रस्य पठनं वा इति यदि वयं पृच्छामः तदा तस्य पठनं न भवति। पङ्क्तिशः सर्ववाक्यानां पठनमेव न। अधीयानोऽपि शास्त्राणि तन्त्रयुक्त्या विना। तन्त्रयुक्तिः नाम केन रूपेण तत् शास्त्रं विन्यस्तमस्ति, केन रूपेण किञ्चन शास्त्रं रचितं, का तत्र रूपरेखा, का परिकल्पना, किमर्थम् अयं विचारः एवं कथितः अस्ति इत्यादि विवेचनेन विना केवलं शास्त्रस्य कण्ठस्थीकरणेन वा
केवलम् आरम्भतः अन्तपर्यन्तं पठनेन वा प्रयोजनं न भवति। उदाहरणार्थं पाणिनि व्याकरणमस्ति, अष्टाध्यायी सूत्राणि सन्ति, सूत्राणां सर्वेषां शब्दशः अर्थं जानाति, किन्तु तत्र सपादसप्ताध्यायी त्रिपादी इत्यादि विभागं कृत्वा तत्र व्यवस्थाः परिकल्पिताः, तत्र अधिकारसूत्राणि भवन्ति, कियत्पर्यन्तम् अनुवृत्तिः इत्यादि युक्तयः तत्र प्रयुक्ताः सन्ति। युक्तीनां परिगणनेन विना केवलं सूत्रं सूत्रार्थं विज्ञाय कदाचित् समग्रग्रन्थस्य तात्पर्यं कश्चन ग्रहीतुं न शक्नोति। ग्रन्थगततत्त्वानां तथ्यानां ग्रहणं यदा क्रियते तदा ग्रन्थविन्यासस्य प्रकारः अपि अवगन्तव्यः इति व्याकरणशास्त्रप्रसिद्धं। तत् आयुर्वेदेपि तथैव। तन्त्रयुक्त्या विना भिषक् कश्चन वैद्यः आयुर्वेदछात्रः केवलं चरकसंहितागतविचारान् पठितवान्, किन्तु किमर्थं कुतः अनेन क्रमेण विचाराः प्रतिपादिताः इति, तत्र काः तन्त्रयुक्तयः सन्ति इति विजानन् यदि न पठति तर्हि न अधिगच्छति शास्त्रार्थान्, तत्र विद्यमानं तत्त्वं कदाचित् सः न गृह्णाति। फ्याक्चुवल् नालेड्ज् इति उच्यते, तेन प्रयोजनं न भवति। कः कदा आगतवान् इत्यादि हिस्ट्री, वयं यदा इतिहासं यदा पठामः केवलं तत्र फ्याक्ट् पठनेन कः राजा कस्य उपरि आक्रमणं कृतवान् इत्यादि, कदा प्रभृति कियत् पर्यन्तं तत्र शासनं कृतवान् इति, एतत् सर्वं फ्याक्ट् भवति, तथ्यं भवति। किन्तु तत् किमर्थं कस्यचित् महाराजस्य विषये पठनीयं, तस्य साधनं किम् आसीत्, अथवा तस्य जीवने अत्यन्तं महत्त्वपूर्णं योगदानं किम् आसीत् इत्यादि तात्पर्यग्रहणेन विना केवलं संख्यानाम् अवधीनां पठनेन यथा प्रयोजनं न भवति, एवम् अस्माकं भारतीयशास्त्राणां केवलम् उपरिप्लवतया तत्र विद्यमान फ्याक्ट् अवगमनेन प्रयोजनं नास्ति। तन्त्रयुक्तीनाम् अवगमनपुरस्सरं शास्त्रविन्यासः, the architecture of the literature has to be known. So to understand the architecture of the literature, तन्त्रयुक्तीनाम् आवश्यकता अस्ति। विशिष्य वैद्यकादिषु शास्त्रेषु, वैद्यकशास्त्रे विशेषेण किम् इत्यपेक्षया किमर्थम् इत्ययम् अंशः महत्त्वम् आवहति। किम् औषधं दत्तम् इत्यपेक्षया किमर्थम् अस्मै इदम् औषधं दत्तम् इत्यादि विवेचनमेव महत्त्वम् आवहति। सर्वत्र पुस्तकं दृष्ट्वा चिकित्सा न क्रियते। यः रोगी तस्य परिस्थितिम् अवलोक्य तदनुगुणं तत्सन्दर्भे तत्र चिकित्सा करणीया। तत्र केवलं पुस्तकं दृष्ट्वा तत्र एवम् उक्तमस्ति अतः मया क्रियते इति न, किमर्थं तत्र एवं तत्र उक्तमस्ति इति अवगम्यते चेत् अयं यः रोगी उपस्थितः सः तत्समानसन्दर्भे वर्तते वा, तत्समानपरिस्थितौ वर्तते वा इति अवगन्तुं शक्नोति। अतः नालेड्ज् आफ् तन्त्रयुक्ति इस् अ मेथडलाजिकल् नालेड्ज्. इट् गिव्स् एन् अण्डर्स्टाण्डिङ्ग् आफ् द आर्किटेक्चर्. तद् ज्ञानेन विना केवलं तत्र फ्याक्चुवल् अध्ययनम् अधिकप्रयोजनं न जनयति इति एतत् अयं श्लोकः अत्यन्तं प्रधानः। तन्त्रयुक्ति ఈజ్ అ రీసెర్చ్ మెథడాలజీ, तंत्रयुक्ति ఈజ్ అ థీసిస్ కన్స్ట్రక్షన్ మెథడాలజీ. तंत्रयुक्तीनाम् अध्ययनेन विना ग्रन्थस्यैव तात्पर्यं नावगम्यते इति यदि वक्तव्यं तर्हि तंत्रयुक्तीनां महत्त्वं कार्यं कियत् इति अस्माभिः अत्र अवगन्तुं शक्यते। किञ्च पुनः आचार्यः चरकः एव पुनः ब्रवीति, एकस्मिन्नपि यस्येह शास्त्रे लब्धास्पदा मतिः स शास्त्रम् अन्यदप्याशु युक्तिज्ञत्वात् प्रबुध्यते इति। अन्यदपि महत् प्रयोजनं तन्त्रयुक्त्या साध्यते। नाम
सर्वस्यापि अध्येतुः किंचन विशिष्टं तत्र कश्चन विशिष्टः गुणः सर्वेणापि शास्त्राध्येत्रा सम्पादनीयः। कः? युक्तिज्ञता। यं कमपि ग्रन्थं गृह्णातु तत्रत्य युक्तीनां ग्रहणं करोति चेत् एकस्य शास्त्रस्य सर्वासां युक्तीनां ग्रहणं यदि क्रियते, यं कमपि शास्त्रं भवान् गृह्णातु स्वयमेव तत्रत्य विचार अवगमनं साधयितुं शक्नोति इति। हौ एम्पवरिङ्ग् नाम कीदृशं सामर्थ्यम् आदधाति शास्त्रविधि तन्त्रयुक्तीनाम् अभ्यासः इति अनेन श्लोकेन ज्ञातम्। तन्नाम एकस्मिन् शास्त्रे का युक्तिः लब्धास्पदा यदि तत्र मतिः, स शास्त्रम् अन्यदपि आशु, अन्यदपि शास्त्रं पुनः तत्र एकं शास्त्रं गुरुमुखात् तत्र काः युक्तयः सन्ति इति तज्ज्ञानपुरस्सरं यदि अधिगच्छति तर्हि अन्यानि शास्त्राणि युक्तिज्ञत्वप्रवृत्तिः अस्ति इति कृत्वा अन्यानि शास्त्राणि अन्यशास्त्रगतविचाराः तत्र स्वात्मानं स्वयमेव विवृणुते तनूं स्वाम् इति उपनिषदि यदुक्तम् आत्मनः विषये युक्तिज्ञत्वं इतरशास्त्रगता अर्थान् स्वयमेव आत्मानं यथा प्रकटयन्ति तथा सम्पादयितुं शक्नोति युक्तिज्ञत्वं। तत्र काः युक्तयः इति पृष्टे सति तन्त्रयुक्तयः एव ताः युक्तयः। तस्मात् तन्त्रयुक्तीनाम् अपि अत्रापि कथम् इति चेत् अग्रे तन्त्रयुक्तीनां नामोल्लेखः क्रियते, लक्षणं कथ्यते, तस्य प्रयोगस्य सन्दर्भः प्रदर्श्यते। आम्, एतस्य सर्वस्यापि कण्ठस्थीकरणं क्रियते इति चेत् नालम्। एतेषां ग्रहणं कृत्वा विशेषेण तस्य प्रयोगः करणीयः। अथवा स्वस्य यदिदं किञ्चन शास्त्रमस्ति तत्र तन्त्रयुक्तीनां प्रयोगः कथं कृतः अस्ति, तस्य वस्तुनिर्माणे, मूलशास्त्रस्य मूलप्रतिपाद्य वस्तुनिरूपणे, तस्य आकारप्रदाने, स्ट्रक्चर्, विचारविन्यासक्रम आपादने, तथा च भाषाशैली परिष्कारे च कथमस्ति इति एकैकः अपि तन्त्रयुक्त्यध्येता यदि स्वस्वशास्त्रस्य ग्रन्थेषु तं विचारं गृहीतुं शक्नोति तर्हि सः एकशास्त्रविदपि अन्यशास्त्रविदपि भवितुमर्हति, सर्वशास्त्रविदपि भवितुमर्हति इति। तस्मात् तन्त्रयुक्तीनाम् अवगमनेन एकविज्ञानेन सर्वविज्ञानसिद्धिः भवितुमर्हति इति अस्माभिः तत्र ज्ञातुं शक्यते। एताभिश्चर्चाभिः किं तत्र निष्कृष्टं भवति इति चेत् अर्थात् तन्त्रयुक्तीनां सिद्धिः न, तन्नाम रिसर्च् मेथडालजी इति तन्त्रयुक्तिः इति वयं यदा वदामः, अर्थात् सिद्धं प्रयोजनं न, साक्षात् स एव उद्देशः तन्त्रयुक्तीनाम् इति एताः विचाराः सूचयन्ति। किञ्च तन्त्रयुक्तीनाम् अन्यदपि वैशिष्ट्यमस्ति, तेषां कस्टमैसबल् नेचर् भवति, अनुकूलयितुं तत्र योग्यता भवति। नाम यथापेक्षितं तथा तेषां चयनम् अस्माभिः कर्तुं शक्यते। पूर्वमपि प्रदर्शितम् अस्माभिः तन्त्रयुक्तीनां समग्रः उपयोगः, संक्षिप्तः उपयोगः, यथापेक्षम् उपयोगः, द्वित्राणामेव युक्तीनाम् उपयोगः, चितानां 12-13 संख्याकानां युक्तीनाम् उपयोगः, अथवा समग्रतन्त्रयुक्तिसाहित्यस्य स्वस्वशोधग्रन्थे उपयोगः इति कस्टमैसबिलिटी इति यत् अस्माभिः दृष्टं तत् शास्त्रेणैव सम्मतमस्ति। तदेव आचार्यः चरकः तद्विषये वदति, तन्त्रे समासव्यासोक्ते भवन्त्येता हि कृत्स्नशः
ఏకదేశేన దృశ్యంతే సమాసాభిహితే తథా ఇది. తన్నామ యస్య గ్రంథస్య సూత్రభాష్యక్రమः अस्ति समासकथनं पुनः व्यासः नाम संक्षिप्य उक्त्वा तस्य विस्तारकथनम् इति समासव्यास विधानमस्ति. तत्र समसनस्यापि तन्त्रयुक्तीनां कार्यमस्ति, विचार विस्तारे अपि तन्त्रयुक्तीनां साहाय्यमस्ति. अतः सर्वासां युक्तीनां समासव्यासात्मके ग्रन्थे प्रयोगः भवति. किंच ग्रंथ एव समासेन यदि कथ्यते, संग्रहेण यदि उच्यते, तत्र एकदेशेन दृश्यन्ते. नाम केचन चिताः, काश्चन चिताः युक्तयः एव उपयोक्तुं शक्यन्ते. अतः कस्टमैसबिलिटी अपि अस्ति, अनुकूलयितुं योग्यत्वम् अस्ति. तर्हि एतानि उपकरणानि सन्ति, यथा तेषाम् आवश्यकता अस्ति तथा उपयोगः कर्तव्यः. एकेनैव स्थिरेण रूपेण उपयोगः इति न, स्वस्व सिद्धान्तं विचारं व्यवस्थितरूपेण प्रतिपादयितुं यावत् तन्त्रयुक्तीनाम् आवश्यकता तावत् संख्याकानां तन्त्रयुक्तीनां कस्टमैसबल् यूसेज् भवितुमर्हति. अन्येपि विद्वांसः कथयन्ति. के.वी. शर्मा इति अत्यन्तं प्रसिद्धः विद्वान् कथयति, इट्स् नाट् एस् इफ् एव्री ऐटम् शुड् बी अप्लैड् इन् केस् आफ् एव्री वर्क् आफ् तन्त्रयुक्ति, नार् इन् द सेम् सीक्वेन्स्. तेनैव क्रमेण समग्रतया सर्वेषामपि उपयोगः करणीयः नास्ति. इट् ओन्ली मीन्स् दट् दीस् आर् द मेथड्स् आफ् प्रेसेण्टेशन् आफ् ऐडियास् इन् अ वर्क् and shall have to be made use of appropriately as required in a context. अपेक्षिते संदर्भे अपेक्षानुगुणं युक्तीनां प्रयोगः कर्तुं शक्यते. अनेन यः तन्त्रयुक्तीनां संग्रहः वर्तते तत्र योजयितुमपि शक्यते. नूतनाः युक्तयः योजयितुमपि शक्याः स्वस्य ग्रन्थस्य विशिष्टतया प्रतिपादनार्थम्. अतः इट इस् एक्स्ट्रीम्लि कस्टमैसबल् एंड एक्स्पाण्डबल् इति इदमपि तत्र तन्त्रयुक्तीनां फंक्षन्स् इति वक्तुं शक्यते, प्रयोजनम् अथवा स्वभावः इति. इदं सर्वं मनसि निधाय तन्त्रयुक्तीनाम् अवगाहनम् अस्माभिः अग्रे कर्तव्यम्. अस्मिन् व्याख्याने तावत् तन्त्रयुक्तीनाम् अवयवविवेचनं कृतवन्तः. तत्र शास्त्रोक्तानि तन्त्रयुक्तीनां प्रयोजनानि, तन्त्रयुक्तीनां कथं प्रयोगः कर्तुं शक्यते इति बोधनं शास्त्रतः यद् ज्ञातं तद्वयं दृष्टवन्तः. इतः अग्रे वयं तन्त्रयुक्ति अवगाहनं कुर्मः. एकैकतन्त्रयुक्तेः नामोल्लेखः, तस्य लक्षणं, तस्य प्रयोगस्य स्थलं, शोधकर्ता कथम् अधुनापि तस्य उपयोगः कर्तुं शक्यते, कश्चन शोधग्रन्थपरामर्शकः अपि कथं तन्त्रयुक्ति उपयोगेन शोधग्रन्थपरामर्शमपि कर्तुं शक्नोति इति तमपि अंशं वयम् अग्रिमेषु व्याख्यानेषु सविस्तरं पश्यामः.